because he is the highest level scholar of the symposium. Uh, he is by age also, he is the senior most. By learning also, he is the most well-read of the scholars. So we are very fortunate, Acharya, that we are having you as our speaker today. It is so fortunate that Acharya is using YouTube also. He is appearing on television channels also. It is very, very rare that a Salakshana Ganapati with extreme command on Siksha, with his extreme command on Veda Swadhyaya, and he is a teacher of Veda Bhashya for several generations of Sikshas. Such a scholar being well versed with using YouTube, appearing on TV channels, and caring to counter all the contemporary criticisms. I was attracted to him when I saw him on a television channel when some people were bringing some Vivaha mantras, and they were saying that according to this mantra, the bridegroom is marrying the bride as the fifth husband. Already the bride is married to four husbands, the Soma, Pusha, Agni, and Gandharva. To all these people, she is already married. And as the fifth husband, I am marrying you. This is what the bridegroom is saying. And one person on the TV channel was also saying that the bride is already married to the Purohit, and then the Purohit is giving to the bridegroom. So then our Salakshana Ganapati Garu was invited by the TV channel. He, with all his elaborate Shastric knowledge, he countered the other side. I do not know how many ordinary audience of the television channels would have understood all the depth that Salakshana Ganapati Garu was sharing on the television channel. But at least we in this group, we are all learned people, so we can follow him. Now he will present his khandana of the Purva Paksha regarding such very bad interpretations of our mantras. With Sashtanga Pranama, I invite you, Salakshana Ganapati. गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परा। मानवस्य उत्तमसंस्कारसिद्ध्यर्थं गौतममहर्षिणा 40 संस्काराः उक्ताः। पक्षान्तरे 48 संस्काराः अपि इत्यपि तस्मिन्नेव सूत्रे तेषामपि विवरणं तत्रैव दृश्यते। सामान्यतः 40 संस्कारैः संस्कृतः ब्रह्मणः सायुज्यं सलोकताम् आप्नोति इति सूत्रान्ते फलसंकीर्तनं दृश्यते। यः पुरुषः जन्मना जातमात्रेण तादृशसम्पन्नो न भविष्यति। यः 40 संस्कारैः संस्कृतश्चेत् स एव उत्तमलोकं स्वर्गादि उत्तमलोकान् प्राप्तुं प्रभवति इति गौतममहर्षि सूत्रानुसारेण सर्वं सुस्पष्टम् अवगम्यते। तेषु मानवस्य अत्युत्तमस्थितिं प्रापयितुं ये संस्काराः महर्षिणा संकीर्तिता वर्तन्ते तेषु मध्ये विवाह संस्कारोऽपि कश्चन। अयं च संस्कारः अत्यन्तं प्रशस्त इति अनेन संस्कारेणैव मानवस्य गार्हस्थ्याश्रम संप्राप्तिर्भविष्यति इति शास्त्रानुसारेण सुस्पष्टम् अवगम्यते। अस्मिन् कलौ प्रायशः यद्यपि अस्माकम् आश्रमाः 4 सन्ति। ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः, सन्यासाश्रमश्चेति।
परं तेषु मध्ये ब्रह्मचर्याश्रममपि विविधतया शास्त्रेषु श्रूयते। उपकुर्वाणब्रह्मचर्यं नैष्ठिकब्रह्मचर्यम् इत्येवं रूपेण। परं नैष्ठिकब्रह्मचर्यं तु निषिद्धं कलौ, अतः उपकुर्वाणब्रह्मचर्याश्रमानुष्ठानमेव अस्माभिः अवशिष्टमस्ति। तदनुसारेण केचन महात्मानः गुरुकुले स्थित्वा गुरूणां समीपं प्राप्य तेषाम् आज्ञानुसारं वेदाध्ययनादिकं कुर्वन्तः सन्तः तदनन्तरं ते गुरूणाम् आज्ञां स्वीकृत्य गार्हस्थ्यं स्वीकर्तुं गच्छन्ति, भार्या परिग्रहार्थं स्वीयगृहं प्रति गच्छन्ति इत्येवं रूपेण गौतममहर्षिणा उक्तं। तदनुसारेणैव लोके व्यवहारस्य चलति। परं नैष्ठिकब्रह्मचर्यं तु कलौ निषिद्धम्। एवमेव वानप्रस्थाश्रमविषयेपि निषेधो दृश्यते। कुत इत्युक्ते वानप्रस्थाश्रमानुष्ठानं तु अरण्ये स्थित्वा तत्र अनुष्ठानं कर्तव्यं भवति। अधुनातने काले एतेषाम् अत्यन्तनियम अभावात्, तपश्शक्तेरभावात् तत्र स्थातुं क्रूरमृगाणां मध्ये स्थातुं शक्तिरेपि नास्ति, असम्भवोऽयं विषयः। सन्न्यासाश्रमस्तु यद्यपि तुरीयाश्रमः अत्यन्तम् उत्कृष्टतमोऽयमाश्रमः, परं तादृश आश्रमानुष्ठानं सर्वेषामपि न सुलभं भवति इति कृत्वा केषाञ्चिदेव तत्र अधिकारो वर्तते इत्यादिकं स च विषयः आस्ताम्। एवं स्थिते मध्ये गृहस्थाश्रमः एक एव अवशिष्टो वर्तते। भार्यापरिग्रहद्वारैव गृहस्थाश्रमप्राप्तिर्भवति इति महर्षीणां वाक्यानुसारेण, आपस्तम्बादि महर्षीणां सूत्रानुसारेण, वेवाह मन्त्राणाम् अर्थानुसारेण च अस्माभिः सुस्पष्टम् अवगम्यते। तत्र विवाहाश्च अष्टविधाः सन्ति इति स्मृतिकर्तृभिः तासु तदीयासु स्मृतिषु अष्टविध संस्काराः वर्तन्ते, अष्टविध विवाहाः वर्तन्ते इति श्रूयते तैरुक्तम्। तेषु मध्ये प्राजापत्यविवाहः, ब्राह्मविवाहः अत्यन्तं प्रशस्ततया परिगणितः तैः महर्षिभिः। ब्राह्मविषये वरं यथावत् सम्पूज्य पिता कन्यां प्रयच्छति। यत्र एवं चलति स च ब्राह्मो विवाहः इति सामान्याकारेण तस्य विवरणम्। उदकपूर्वं कन्यादानम् अत्यन्तं प्रशस्तमिति आपस्तम्बमहर्षीणां, तदुपरि इतोपि अन्येषां महर्षीणामपि नियमानुसारेण, तेषाम् आज्ञानुसारेण, तेषां वचनानुसारेण च सुस्पष्टम् अवगम्यते। एवमेव प्राजापत्यविवाहः, तत्र पितुः कन्यापितुः अयमभिप्रायः। उभयोरपि शासनरूपेण धर्मानुष्ठानपूर्वकमेव भवतोः गार्हस्यानुष्ठानं भवतु इत्येवं रूपेण तदीय आशयः, पितुः आशयः तत्र प्रकटितो वर्तते। तदनुसारेणैव गार्हस्थ्यं सम्प्राप्तं भवति इति कृत्वा तद्विधानमपि अत्यन्तं प्रशस्तमेव भवति प्राजापत्यविवाहः। तदर्थम् एवं रूपेण इतोपि अन्ये विवाहविशेषाः वर्तन्ते। राक्षसविवाहः, गान्धर्वविवाहः इत्यादिकं क्षत्रियाणाम् अन्येषां च भवति इति स च विषयः एवम् अस्ति। अस्तु, तत्र अस्मिन् विवाहविषये मन्त्रार्थविचारे कृते सति प्रायशः बहु विशेषाः तत्र दृश्यन्ते। कन्यादान उदकपूर्वकं कन्यादानं, तदनन्तरं मङ्गलसूत्रधारणं, तदनन्तरम् अक्षतारोपणम्, एवं रूपेण युगच्छिद्राभिषेकः इति कश्चन विशेषः स च चलति। तदनन्तरं प्रधानहोमाः, तदनन्तरं स्थालीपाकादिविशेषाः, गृहप्रवेशः, गन्धर्वस्थापनम्, अरुन्धतीदर्शनम् इत्येवं रूपेण सप्तपदी इत्येवं रूपेण बहवो विशेषाः तत्र दृश्यन्ते। तेषां सर्वेषामपि
अग्निस्थापनपूर्वकमेव अग्निप्रार्थनानुसारमेव अग्नेः अनुग्रहेणैव तादृशक्रियाकलापविशेषाः प्रचलन्ति इति सुविदितोऽयं विषयः। तत्र सर्वत्रापि मन्त्रार्थविचारे कृते सति देवानाम् अनुग्रहेणैव अयं विवाहः प्रचलति इति सुस्पष्टम् अवगम्यते। यद्यपि कन्यादानं कन्यादाता वरस्तु प्रतिगृहीता इत्येवं रूपेण व्यवस्था दृश्यते। तत्र दानविषये प्रायशः प्रतिग्रह अधिकारः ब्राह्मणानामेव अन्येषां नास्ति इति शास्त्रानुसारेण ज्ञायते। तथापि कन्यादानविषये प्रतिग्रह अधिकारः अन्येषामपि अस्ति। लोकेपि केचन प्रतिग्रहं न कुर्वन्ति, अप्रतिग्रहशीलाः केचन महात्मानः सन्ति। तैरपि कन्यादानं स्वीक्रियते, तत्र दोषो नास्ति। दानेष्वपि इतरदानापेक्षया दाने स्वीकृतेपि दोषो नास्ति इति केरदानेन तादृश दोषराहित्यं कस्मिन् दाने स्वीकृतेषु दोषसाहित्यम् इत्येवं रूपेण व्यवस्था तु श्रुतिवाक्यानुसारेण तत्तत् श्रुतिषु तथा यथा दृश्यते तदनुसारेण अस्माभिः ज्ञातव्यं भवति। परन्तु कन्यादानविषये तु तथा नास्ति, तत्र दोषो नास्ति, स्वीकर्तुं शक्यं, स्वीकरणीयं च, नो चेत् गार्हस्य आश्रमसिद्धिरेव न भविष्यति। अतः कन्यादाने दोषो नास्ति इति सर्वैरपि अङ्गीकृतोऽयं विषयः। एवं स्थिते सर्वत्र मन्त्रार्थविचारे देवतानां सम्बन्धः दैवानुग्रहेणैव अयं विवाहः चलति इति सुस्पष्टम् अवगम्यते। तत्र ददामीत्यग्निर्वदति तथेति वायुराहततो हन्तेति सत्यं चन्द्रमाः आदित्यः सत्यमोमिति आपस्तत् सत्यमाभरन्। इमानि वाक्यानि श्रूयन्ते अत्र। तत्र ददामीत्यग्निर्वदति वराय इमां कन्याम् अहं ददामीति अग्निर्वदति इति मन्त्रेण श्रूयते। परन्तु पिता ददाति वा अग्निर्ददाति वा? कन्यायाः पिता उत्पादकः दाता स एव। जन्म प्रभृति यावत् विवाहपर्यन्तं पोषणादिकं सर्वमपि स एव चकार। स एव वरान्वेषणं कृत्वा योग्याय वराय इमां कन्यां ददाति इति लोकव्यवहारः। एवं स्थिते श्रुतिस्तु व्याचष्टे ददामीत्यग्निर्वदति इति वदति। अहं ददामि इति अग्निर्वदति, तत् कथं सङ्गच्छते? तथेति वायुराहततु अग्निना यदुक्तं वराय अहं ददामीति अग्निवचनं यत् तद्विषये अहं तु अङ्गीकरोमि। तथा अग्निः ददातु वराय इमां कन्याम् अग्निः ददातु इत्येवं रूपेण अंगीकारं प्रकटीकरोति वायुः किल। तथेति वायुराहततु हन्तेति सत्यं चन्द्रमाः। चन्द्रः तदनन्तरम् अग्निवायुभ्यां यादृश अंगीकारः दानविषयकः अंगीकारविषयकः यो विषयो वर्तते तदुभयमपि अहम् अङ्गीकरोमि। मम आनन्दाय एव भवति। अहं तु अत्यन्तं सन्तुष्टो भवामि। अग्निवचनं श्रुत्वा वायुवचनं श्रुत्वा अहं तु अत्यन्तं सन्तुष्टान्तरङ्गोऽस्मि इत्येवं रूपेण चन्द्रमाः वदति इति वदति तत्र वाक्ये श्रूयते। हन्तेति सत्यं चन्द्रमाः आदित्यः सत्यमोमिति। अनन्तरम् आदित्यः त्रिभिः यादृश अङ्गीकारादिकं प्रकटितं तत्र ओम् इति ब्रवीम्यहम् इति वदति आदित्यः। ओम् इत्यङ्गीकारे इत्यर्थः। अहमपि अङ्गीकरोमि। त्रिभिः यत्कृतं यदुक्तं तत्सर्वमपि ममापि इष्टमेव भवति इत्येवं रूपेण स्वीय अनुमतिं प्रकटयति आदित्य इत्यर्थः। आदित्यः सत्यमोमिति
आपस्तत्सत्यमाभरन् अनन्तरम् अद्देवताः ता अपि स्वीय अनुमतिं प्रादुः। तर्हि अद्देवतानां तत्र यद्यपि प्रथमतः अग्निः, अनन्तरं वायुः, अनन्तरम् आदित्यः इत्येवं रूपेण देवेषु मध्ये अत्यन्तं प्रशस्ताः, तथापि अद्देवतानां तादृशप्रशस्तिरस्ति वा इति चेत् उदकपूर्वकं कन्यादानं कर्तव्यम् इत्येवं रूपेण आपस्तम्बादि महर्षीणां वाक्ये आपस्तत्सत्यमाभरन् अद्देवता संकीर्तनमस्ति इति कृत्वा अद्देवता अपि मम अस्माकमपि कन्यामिमां वराय दानविषये अत्यन्तं सन्तोषः पूर्वम् अग्नि वायु आदित्यैः यादृश दानसङ्कल्पादिकं वा अङ्गीकारादिकं वा उक्तं तत्सर्वमपि वयमपि अङ्गीकुर्मः इत्येवं रूपेण देवतानुमोदादिकं सर्वमपि तत्र दृश्यते। अत्र एतत् सर्वं किमर्थम् इति न ज्ञायते। लोके तु सर्वे किं भावयन्ति इति चेत् यद्यपि कश्चन कन्यादाता वर्तते, कन्या काचन, वरस्तु प्रतिग्रहार्थं स तु संसिद्धः, एवं त्रिभिः विवाहः निष्पद्यते, तत्र कः सम्बन्धः देवताभिः साकं सम्बन्धः किमर्थः इति खलु लोके सर्वेषाम् अभिप्रायः एवं वर्तते खलु। यद्यपि देवता संकीर्तनं मन्त्रेषु दृश्यते, देवतास्तु न दृश्यन्ते, न प्रत्यक्षीभूता भवन्ति, अप्रत्यक्षभूतदेवताभिः साकं सम्बन्धः अस्ति इति कल्पनामात्रेण सर्वेषामपि विश्वासः भविष्यति वा नैव ज्ञायते। परन्तु अधुनातने काले ये तु चार्वाकमतम् अवलम्बिन चार्वाकमतावलम्बिनो वर्तन्ते ते तु प्रत्यक्षमेकमेव प्रमाणमिति खलु तेषाम् अभिप्रायः। तत्काले अधुनातने काले देवताः न दृश्यन्ते इति कृत्वा देवता न सन्ति, वरस्तु दृश्यते इति कृत्वा वरः अस्ति, यत् प्रत्यक्षं तदेव प्रमाणम् अस्माकम्, अनुमानादिकं वा शब्दो वा न प्रमाणम् अस्माकम् इति खलु चार्वाकानां मतम्। तदनुसारेणैव अधुनातने काले सर्वेपि व्यवहरन्ति खलु। तथापि अस्माभिः मन्त्रपूर्वकमेव तेषामपि मन्त्रपूर्वकतयैव विवाहानुष्ठानं कर्तव्यमिति अभिप्रायः। परं मन्त्रार्थे विश्वासस्तु तेषां नास्ति। किमिति मन्त्रस्तु आवश्यकः, मन्त्रार्थः अनावश्यकः, तत्र को अभिप्रायः। एवं रूपेण लोके व्यवहारः तथा अस्ति आस्ताम्। एवं रूपेण सर्वं दैवानुग्रहेणैव सर्वं चलति इत्यादि अत्र वक्तुमेव इदम् उपाख्यानं मया प्रकटितम्। अनन्तरं पाणिग्रहणसन्दर्भे गृह्णामि ते सुप्रजास्त्वाय हस्तं मया पत्या जरदष्टिर्यथा सः भगो अर्यमास विता पुरन्धिः मह्यं त्वा दुर्गार्हपत्याय देवाः इति कश्चन मन्त्रो वर्तते। वरः एवं वदति, हे वधू, तव हस्तम् अहं गृह्णामि सुप्रजास्त्वाय। शोभना प्रजा यस्याः सा सुप्रजा तस्याः भावः सुप्रजास्त्वं, तस्मै सुप्रजास्त्वाय सत्सन्तान सौभाग्य सिद्ध्यर्थम् अहं तव हस्तं स्वीकरोमि। అంటే పాణిగ్రహణార్థం స్వీకరోమి ఇత్యర్థः। పాణిగ్రహణం करोति इत्युक्ते सत्सन्तान सौभाग्य सिद्ध्यर्थमेव विवाहानुष्ठानम् अहं तु अङ्गीकरोमि, तदर्थमेव अत्र अहम् आगतोऽस्मि इत्येवं रूपेण स्वीयभावं प्रकटयति। गृह्णामि ते सुप्रजास्त्वाय हस्तं मया पत्या जरदष्टिर्यथा सः इति वर्तते। जरावस्थापर्यन्तं त्वं स्याः तिष्ठ इत्येवं रूपेण प्रार्थना। अनेन ज्ञायते, किं ज्ञायते, तस्याः दीर्घायुष्यं प्रार्थयते इत्यर्थः। नो चेत् जरावस्थापर्यन्तं तव स्थितिः अस्तु इत्युक्ते मध्ये अपमृत्युग्रस्ता न मा भूः इत्येवं रूपेण अयं विषयः अर्धसिद्धो भवति खलु। अनन्तरं वदति गृह्णामि ते सुप्रजास्त्वाय हस्तं मया पत्या जरदष्टिर्यथा सः
भगो अर्यमा सविता पुरंधि मह्यं तवादुः गार्हपत्याय देवाः इति वर्तते। भगः अर्यमा सविता पुरंधि, पुरंधि शब्देन इन्द्रः उच्यते इति भाष्यम्। अनेन ज्ञायते भगः अर्यमा सविता पुरंधि इन्द्रः त्वा त्वां मह्यम् अदुः गार्हपत्यार्थं गृहस्थाश्रमार्थं त्वाम् अदुः इत्येवं रूपेण मंत्रार्थविचारः। अत्र अधुना कन्या पिता कन्यां वराय ददाति वा, एते देवाः ददति वा, एतेषां कः सम्बन्धः? परन्तु मन्त्रे तु देवता संकीर्तनं दृश्यते। अपि च इतोपि एको विषयः कश्चन अस्माभिः ज्ञातव्यो भवति। अत्र भगः अर्यमा सविता त्रयोऽपि शब्दाः एकार्थकाः दृश्यन्ते। साहित्य मर्यादायां भगशब्दस्य यो अर्थः स एव अर्यमा, अर्यम्णोऽपि एवमेव आदित्यस्यापि। परन्तु वेदमन्त्रेषु भिन्न भिन्नार्थकत्वं दृश्यते। यः खलु वे ददाति सोऽर्यमा इति विवरणमस्ति एकत्र। यः ददाति दानशीलो भवति पुरुषः, देवविशेषो वा देवो वा देवताविशेषो वा, सः अर्यमा। कस्याञ्चित् अवस्थायां काञ्चन क्रियां प्रति कदाचित् कस्यचित् अभिप्रायभेदः श्रुतिषु तत्तत् कर्मसु तदनुसारेण नामनिर्देशः तदा क्रियते। इत्येवं रूपेण मन्त्रेषु ततः श्रवणं भवति। इतोपि अपि च भगशब्देन सौभाग्यवान् देवः इति अर्थवर्णनं कर्तुं शक्यते। परन्तु साहित्यमर्यादानुसारेण भगः इत्युक्ते सूर्यस्यापि अर्थः वक्तुं शक्यते। परं कदाचित् सन्दर्भानुसारेण दान खलु प्रणो यच्छत्वर्यमा प्रभगः प्रबृहस्पतिः प्रदेवाः प्रोतसो नृता प्रवाग्देवी ददातु नः अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदय इति वेदमन्त्रेषु कश्चन भागः एवं श्रूयते। तत्र भगशब्दोऽपि वर्तते। प्रणो यच्छत्वर्यमा प्रभगः प्रबृहस्पतिः। बृहस्पतिः भगः अर्यमा प्रकृष्टतया यच्छतु ददातु। दानविषये सामर्थ्यं तेषां प्रदर्शितमत्र दृश्यते। अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदय, दातुम् एतान् प्रेरय इत्येवं रूपेण अर्थवर्णनविषये अर्यमणम् अर्यमा बृहस्पतिः इन्द्रः एतान् त्रीनपि देवताविशेषान् दातुं यथा समर्थाः भविष्यन्ति तथा तान् कुरु। दातुं ते तु यथा उद्युक्ता भवेयुः तथा कुरु इत्येवं रूपेण प्रार्थना दृश्यते। कदाचित् दानशीलत्वं तेषामस्ति इति अनेन ज्ञायते। एवं सन्दर्भानुसारेण यद्यपि एकार्थकत्वस्य सत्त्वेपि क्रियाविशेषानुसारेण सन्दर्भानुसारेण कर्मानुसारेण च तत्तत् कर्मसु क्रियानुष्ठानद्वारा अर्थान्तरवर्णनमपि तेषां सङ्गच्छते। इत्येवं रूपेण अस्माभिः विभावनीयं भवति। एवं स्थिते विवाहानन्तरम् अधुना तु एते देवाः हे वधू त्वां मह्यम् अदुः प्रादुः इत्येवं रूपेण स्वयं वरः वधूं प्रति वदति इति मन्त्रार्थः। कथमिदं सङ्गच्छते? साक्षात् पिता तत्र वर्तते। अहमेव पोषकः जनकः। एतावत्पर्यन्तं मम पोषणे इयं वृद्धिं प्राप्ता। अधुना तु तुभ्यं ददामि इत्येवं रूपेण मन्यते सः। परन्तु वरस्तु वदति भगादयः देवविशेषाः मां मह्यं त्वाम् अदुः इति। सङ्गच्छते वा न वा? अङ्गीक्रियते वा न वा?
ये तु केचन न अङ्गीकुर्वन्ति, परन्तु मन्त्रार्थः एवमस्ति। परन्तु इतोपि इतोपि विशेषः कश्चन अस्माभिः ज्ञातव्यो भवति। विवाहानन्तरं गार्हस्थ्यं स्वीकृत्य स्थितिकाले अस्माकं सौभाग्यादिकं धनधान्यादिकं पोषणादिकं सत्सन्तानसौभाग्यादिकं च यथा भविष्यति तदर्थं देवताप्रार्थनादिकं कर्तव्यम् इत्येवं रूपेण पश्चात् अनन्तरकाले वधूवरयोः तादृश अभिप्रायः अस्ति वा न वा? लोके अधुना अस्माभिः अनुभूयते अयं विषयः। स च विषयः विवाहकाले मन्त्रार्थपरिज्ञानं स एव अर्थः अत्र अस्ति इति अस्माभिरुक्ते नाङ्गीकुर्वन्ति। किमर्थम्? परन्तु अन्नप्राप्तिः, वस्त्रप्राप्तिः, धनधान्यप्राप्तिः, तदनन्तरं सन्तानप्राप्तिः इत्यादितादृशसिद्ध्यर्थं दैवानुष्ठानम् इत्यादिकं सर्वमपि कुर्वन्त्येव। विना दैवानुग्रहम् अस्माकं किमपि एतादृश परिगणितपदार्थेषु मध्ये यस्य कस्यापि पदार्थस्य प्राप्तिर्भविष्यति वा? नैव वक्तुं शक्यम्। सर्वं दैवाधीनं, दैवाधीनं जगत् सर्वं मन्त्राधीनं दैवतम् इत्येवं रूपेण वाक्यानि दृश्यन्ते खलु। अतः वरस्तु एवं वदति, भगो अर्यमा सविता पुरंधर्मह्यं त्वादुः गारुहपत्याय देवाः इति। अनन्तरं स्वगृहं प्रति इमां वधूं नयति वरः। गृहप्रवेशविषये तत्र कश्चन मन्त्रः वर्तते, पूषात् वेतो नयतु हस्तगृह्याश्विनं त्वा प्रवहताकुं व्रतेन गृहान् गच्छ गृहपत्नी यथासो वशिनी त्वं वितथमावदासि इति अयं मन्त्रः। अत्र रथेन वरः इमां वधूं स्वगृहं प्रापयति इति वाक्यार्थः सामान्यकालेन। रथं विना तेषु कालेषु तस्मिन् काले सामान्यकालेन रथेन साकमेव गमनं भवति। अधुनातने काले तु रथानां दर्शनं न भवति। इतोपि वाहनविशेषाः अस्माकम् अधुना उपलभ्यन्ते। स च विषयः आस्तां। प्रायशः मन्त्रेषु पुराणेषु च रथादि विशेषाः तत्र दृश्यन्ते खलु। रथेन साकं इमां वधूं स्वगृहं प्रति नयति। तत्काले अयं मन्त्रः पठितो वर्तते वरेण। प्रारम्भे किमस्ति इत्युक्ते, पूषात् वेतो नयतु, हे वधू त्वां पूषा नयतु हस्तगृह्य, भवदीय हस्तं स्वीकृत्य पूषा देवविशेषः कश्चन त्वां नयतु इत्येवं रूपेण तत्र अर्थः दृश्यते। परन्तु रथेन साकं स्वगृहं प्रति नयनमिति प्रतिज्ञातो विषयः। पूषैव स्वगृहं प्रति नयतु इति अत्र दृश्यते। कथमिदं सङ्गच्छते? अत्र व्यवस्था काचन अस्माभिः आश्रयणीया भवति। यद्यपि रथः गृहाभ्यन्तरं प्रति नेतुं न शक्यते, गृहात् बहिः स्थाने किञ्चित् दूरे वा यत्र क्वापि निक्षिप्यते, अस्माभिः तत्र गत्वा रथारोहणं क्रियते। एवं खलु लोके व्यवहारः। तत्र यद्यपि वर एव सर्वं करोति इति तस्यैव अधिकारः स्वगृहं प्रति नयनं। गृहान् गच्छ गृहपत्नी यथासो वशिनी त्वं वितथमावदासि इति पश्चात् मदीय गृहान् प्रति त्वं गच्छ आगच्छ इत्येवं रूपेण वधूं प्रति वरवचनम्। अनन्तरमपि तदीय गृहान् प्रदर्शयति। मदीया गृहाः इमे, तदर्थम् अस्माभिर्गम्यते इत्येवं रूपेण पश्चात् उत्तरमन्त्रेषु अपि तादृशार्थवर्णनं तथा वर्तते। परं तथा च पूषात् वेतो नयतु हस्तगृह्य इत्यत्र केषाञ्चित् अभिप्रायविशेषः।
ते तु सर्वं मन्त्रार्थं प्रारंभ प्रभृति मंत्र अंतपर्यन्तं वा इतोपि पूर्वमन्त्रार्थविचारो वा पश्चात् वर्तते वा प्रकरणं किमस्ति कथं वा अस्माभिः ज्ञातव्यम् इत्येवं रूपेण विचारः तैः न क्रियते इति अहं मन्ये। हस्तगृह्य इत्येवं रूपेण वाक्यमात्रं स्वीकृतम्। ओ अयं तु यः कश्चन देवः पूषा तव हस्तं गृह्णाति इति खलु अपवादरूपेण बहिः प्रकट्यते तैः। वरसम्बन्धिनी वरस्य अधिकारो वर्तते तस्याः हस्तग्रहणे वरस्यैव अधिकारो वर्तते। अन्यस्य कथं वा हस्तग्रहणस्य अधिकारो भविष्यति? न भविष्यति खलु इति कृत्वा दोषः कश्चन। मन्त्रेषु इतोपि अन्येन इयं हस्तद्वारा स्वीकृता इत्येवं रूपेण आक्षेपः प्रकट्यते। एवं सम्यक् अस्ति वा? अपि च पूषशब्दार्थः आदित्यः इति भाष्ये वर्तते। आदित्यः आदित्यलोकं परित्यज्य भूलोकम् आगत्य अस्याः हस्तं गृह्णाति वा? तस्य अत्र भूलोकं प्रति आगमने अस्माकं शक्ति सूढुम् अस्माकं शक्तिरस्ति वा भवेद् वा? तावत् दूरे आदित्ये स्थिते सति अत्र अस्माभिः स्थातुं नैव शक्यते। तादृश शक्तिमान् सः आदित्यः स तु आगत्य इमां गृह्णाति वा? किमर्थम् उच्यते तथा? सङ्गच्छते वा न वा अयं विषयः इति मनसि किमपि अनालोच्य स्वेच्छानुसारेण अर्थः कथं वा सङ्गच्छते वा इत्यपि किमपि नालोचयन्ति। अतः भावना कर्तव्या। अस्माभिः मया एवं क्रियते इत्युक्ते देवता अनुग्रहपूर्वकमेव मया इदं सर्वमपि क्रियते। तत्र किञ्चित् अहम् अनुष्ठानकाले सुरुक्षुवादिकं वा इतोपि पात्रान्तरं वा स्वीकर्तुं कश्चन मन्त्रविशेषः अत्र अस्माभिः उपयुज्यते। देवस्य त्वास पितुः प्रसवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् इति मन्त्रः। देवस्य प्रेरकस्य परमात्मनः प्रसवे अनुज्ञायां सच्चां दैवाधीनं भवति इत्यर्थः। दैव प्रेरणां विना अस्माकं किमपि न चलति। प्रेरणानुसारमेव कर्म अस्माभिः क्रियते इति वक्तुमेव अत्र सवितुः प्रसवे इति पदप्रयोगः। देवस्य सवितुः प्रेरकस्य परमात्मनः प्रसवे अनुज्ञायां सच्चां अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम्। यद्यपि स्वीय बाहुभ्यामेव स्वीकरोति सृचं वा स्रुवं वा, स्वीय हस्ताभ्यामेव स्वीकरोति सृचं वा स्रुवं वा पुरोडाशं वा इतोपि पात्रान्तरविशेषं वा, तथापि किं वदति? अश्विनी सम्बन्धिभ्यां पूषसम्बन्धिभ्यां देवताविशेषाभ्यां स्वीकरोम्यहम् इति वदति। किमर्थमेवं? स्वीयबाहुभ्यामेव स्वीकरोति। तत्र बाह्वोः हस्तयोश्च अश्विनी देवता बुद्धिः कर्तव्या, पूषदेवता बुद्धिः कर्तव्या। एवं रूपेण उपासना विशेषः वेदेषु प्रति मन्त्रेपि एवमेव प्रायशः सामान्याकारेण मन्त्रान्तरेषु वा अस्मिन् मन्त्रे वा यत्र क्वापि इयमेव भावना सर्वत्रापि चलति। कुत इत्युक्ते निकृष्टे उत्कृष्टदृष्टिः कर्तव्या इति नियमः। ब्रह्मदृष्टिरुत्कर्षात् इति ब्रह्मसूत्रमेकमस्ति। आदित्यो ब्रह्मेत्युपासीत मनो ब्रह्मेत्युपासीत इत्येव इत्यादि वाक्येषु मनसि ब्रह्मदृष्टिः, आदित्ये ब्रह्मदृष्टिः, उत्कृष्टदृष्ट्या उपास्यमानं वस्तु नीचमपि उत्कृष्टं भवितुमर्हति इत्येवं रूपेण तथा तादृशभावनाविशेषाः प्रायशः उपनिषत्सु वा वेदमन्त्रेषु वा सर्वत्रापि एवं दृश्यन्ते। तदनुसारेण यद्यपि स्वीयबाहुभ्यामेव श्रुवादिग्रहणे क्रियमाणेपि परन्तु
अश्विनी देवता संबंधिभ्यां पुष देवता संबंधिभ्यां बाहुभ्यां हस्ताभ्याम् अहं स्वीकरोमि इति वदति। इत्युक्ते ब्रह्मदृष्टिरुत्कर्षात् इति ब्रह्मसूत्र अनुसन्धेयमत्र, ब्रह्मसूत्रार्थो अनुसन्धेयः। तत्र भाष्यकारः एवं वदन्ति, मन्त्रिः मन्त्रिषु अथवा मन्त्रिणी राजदृष्टिं कृत्वा ओ मन्त्रिन् त्वं राजा भवसि, राज्ञा यत् कर्तव्यं तत्सर्वमपि त्वयैव क्रियते। एवं रूपेण स्तुतौ क्रियमाणायाम् अनन्तरं सुलभतया अस्माकं कार्यं सर्वमपि सेत्स्यते। परं राजनि मन्त्रिदृष्टिर्न कर्तव्या। यद्यपि मन्त्रिणैव सर्वं कार्यं प्रचाल्यते क्रियते इति कृत्वा मन्त्रिण एव अधिकारः इति मनसि निधाय राजसमीपं गत्वा, ओ राजन्, तव मन्त्री सर्वं करोति, त्वं तु केवलं सिंहासने स्थित्वा तिष्ठसि इत्युक्तं चेत् अस्माकं कार्यं किमपि न भविष्यति। इतः परम् अल्पे पदार्थे उत्कृष्ट भावना कर्तव्या, न तु उत्कृष्टे अल्पभावना कर्तव्या इति ब्रह्मदृष्टिरुत्कर्षात् इति सूत्रार्थः। तदनुसारेण अत्र तु भावना विशेषानुसारेण देवता बुद्ध्या देवतानुसारेण देवता द्वारा इदं कर्म क्रियते चलति इत्युक्ते तस्य कर्मणः उत्कृष्टत्वं तदेव छान्दोग्योपनिषदि एकं वाक्यं, यदेव विद्यया करोति श्रद्धया उपनिषदा तदेव वीर्यवत्तरं भवति। यद्यपि अस्माभिः क्रियते ज्ञानपूर्वकं कर्तव्यं भवति। कर्मांग उपासना विशेषाश्च सन्ति कर्मसु। कर्मानुष्ठानकाले एतादृश कर्मांगोपासना सहिततया कर्माणि ये अनुतिष्ठन्ति तदीय कर्माणि वीर्यवत्तराणि भवन्ति, फलाधिक्यं तेषां दृश्यते इत्यर्थः। यदेव विद्यया श्रद्धया उपनिषदा करोति तदेव वीर्यवत्तरं भवति इति खलु छान्दोग्यवाक्यमस्ति। अतः पूषात् वेतो न यतु हस्तगृह्याश्विनौ त्वा प्रवहतागं रथेन। यद्यपि वरः वधूं स्वीकृत्य रथं प्रति नयति नाहं, परन्तु पूषानुग्रहेण पूषदेवतानुमच्य पूषदेवतया साकं अहं तु त्वां स्वीकरोमि इत्येतादृश भावनां कुरु। को दोषः? तत्र विप्रतिपत्तिः का? तादृश वाक्यम् उच्चरितुं न प्रभवसि वा, वाक् नागच्छति वा, को दोषः? तथा भावना कर्तव्या। भावनया विशेषफलं भविष्यति। मास्तु मम विशेषफलम् इति यः कश्चन वदति चेत् स तु मूर्खः। तथैव उपदिशन्ति मन्त्राः। पूषात् वेतो न यतु हस्तगृह्य अश्विनौ त्वा प्रवहतागं रथेन। अनन्तरं रथ प्रयाण विषये अश्विनी देवतयोः अनुमतिं प्रार्थयते। अश्विनी देवतानुग्रह अनुमतिः अस्माकम् आवश्यकी इति वदति। किमर्थम्? अश्वः गच्छति, शकटः गच्छति, तदनुसारेण स्वगृहं प्रति गमिष्यति। मध्ये अश्विनी देवता सम्बन्धः किमर्थः? श्रुतौ वर्तते अश्विनौ त्वा प्रवहतागं रथेन। अश्विनी देवतानुग्रहेण प्रवहणं नाम प्रकर्षेण वहनं नयनं स्वगृहं प्रति नयनम् इत्येव यद्यपि अर्थः भवति, तथापि अत्र प्रवहणशब्देन अनुमतिरुच्यते इति भाष्यम्। अश्विनी देवता अनुमतिः प्रायशः अस्माकं अहं तु गन्तुमिच्छामि, भवतां विषयेऽस्मिन् अनुमतिर्वर्तते वा इति वृद्धान् प्रति वचनम् अस्माकं गृहेष्वपि सर्वदा वर्तते खलु। तेषाम् अनुमतिं विना अहं तु न गच्छति वा? एवं गमिष्यत्येव अवश्यं, परन्तु गौरवातिशयेन वर्च्यते। एवं खलु अश्विनौ त्वा प्रवहतागं रथेन। अनन्तरं शृण्वन्तु, गृहान् गच्छ गृहपत्नी। गृहपत्नी इति वर्तते। वरस्य ये गृहाः वर्तन्ते
तेषाम् इयं पत्नी इत्युक्ते पतिः इत्यर्थः। पतिशब्दस्य पत्युर्नो युजसंयोगे यदि व्याकरणमर्यादानुसारेण नकारादेशो भवति पत्नी इति भवति इति व्याकरणमर्यादा। पतिरित्युक्ते अर्थः कः? रक्षक इति वा ईश्वरी इति भाष्यमस्ति। तदीयगृहस्य प्रभुत्वं तस्याः वर्तते इत्यर्थः। प्रभुत्वं ददाति अधुना वरः स्वीय भार्यायै पत्न्यै प्रभुत्वं गृहपतित्वं पत्नीत्वं सामर्थ्यम् ईश्वरीत्वं सम्पादयति इत्यर्थः। पतिशब्दस्य अधिकारार्थे प्रयुज्यमानः अयं पतिशब्दः। पतिशब्दप्रयोगाः बहवः सन्ति। धनपतिः, प्रजापतिः, गणपतिः इत्येवं रूपेण। तर्हि गणपतिः इत्युक्ते गणानां पतिः गणपतिः, पतिरित्युक्ते प्रभुः रक्षकः इति वा प्रभुरिति वा अर्थवर्णनम्। धनस्य पतिः कुबेरः, धनस्य पतिः परिपालकः रक्षको वा अधिपतिर्वा इत्येवं रूपेण। प्रजापतिः सृष्टिकर्ता ब्रह्म, प्रजानां पतिः, पतिः उत्पादकः रक्षकः सृष्टिकर्ता इत्येवं रूपेण। एवं रूपेण पतिशब्दस्य अनेके अर्थाः सन्दर्भानुसारेण अस्माभिः शास्त्र व्यवहारे वर्तते खलु। तद्वत् अत्रापि गृहपत्नी वशिनी त्वं विदथमावदासि, अनन्तरं वदति विदथमावदासि गृहं गत्वा विदथम् आवदासि। विदथशब्देन यज्ञानुष्ठानविशेषः इत्यर्थः। तदीयं सर्वमपि वक्तुं प्रभवसि इति अत्र गमनकाले वदति वरः वधूं प्रति। अस्याः कन्यायाः कस्मिन् वयसि विवाहः चलति इति चिन्त्यते चेत् प्राचीनकालानुसारेण अल्पे वयस्येव, यद्यपि विवाहः निबन्धनम् अस्माभिः श्रूयते, तदनुसारेण पूर्वम् आसीत्। अधुनातने काले तु तादृश निबन्धनं नाङ्गीकुर्वन्ति, परन्तु मास्तु। तथापि प्रायशः 20 वयः, तदपेक्षया न्यूनं वयः, इतोपि एवम् ईषद्वैषम्यं तस्मिन् काले विवाहः चलति इत्युच्यताम्। तत्काले अस्याः यज्ञानुष्ठानं प्रति वक्तुं शक्तिरस्ति वा स्याद् वा ऊहितुं शक्यते वा? पुरुषाणामेव नास्ति। तद्विषये येषां परिश्रमो वर्तते ते एव वक्तुं प्रभवन्ति। एकस्मिन् शास्त्रे ये विशेषाः वर्तन्ते, शास्त्रान्तर कृतपरिश्रमाः ये वर्तन्ते ते वक्तुं न प्रभवन्ति। इत्येव शास्त्र व्याकरणं ये जानन्ति ते तु न्यायं न वक्तुं प्रभवन्ति, न्यायं ये जानन्ति ते व्याकरणं वक्तुं न प्रभवन्ति। एवं खलु भिन्नभिन्नशास्त्रविज्ञानं। तन्तु अधुना विदथमावदासि इति वदति इत्येवं रूपेण। किमर्थम् इत्युच्यते, किमर्थम् एतत् सर्वं प्रतिपाद्यते मया इत्युक्ते अतीत बुद्ध्यतीतं विज्ञानं यद्वर्तते तत्सर्वमपि मन्त्रेषु दृश्यते। इत्येवं रूपेण पूषात्वेतो न यतु हस्तगृह्याश्विनौ त्वा प्रवहतागं रथेन गृहान् गच्छ गृहपत्नी यथासो वशिनी त्वं विदथमावदासि इत्युक्तं। तत्र का अनुपपत्तिः? अनुपपत्तिं कथञ्चित् उत्पाद्य अस्मदुपरि दोषम् आरोप्य, मन्त्रेषु दोषम् आरोप्य किं लाभं प्राप्नुवन्ति? ये आरोपयन्ति तेषाम् अभिप्रायः कः इति अस्माभिः न ज्ञायते। केवलम् अस्मदुपरि दोष आविष्करणं वा तावता को लाभः भवतां? मन्त्रेषु दोष आविष्करणं वा तावता को लाभः तेषां? किमपि नास्ति। पापमेव भविष्यति, पापमेव सम्पादयन्ति इत्येव वक्तुं शक्यम्। अनन्तरं प्रधानहोमविषये, प्रधानहोमानुष्ठानम् अवश्यं कर्तव्यं भवति। नो चेत् अस्याः गोत्रपरिवर्तनं, वरगोत्रं प्रति अस्याः सम्बन्धः न भविष्यति इति तदनुसारेण तदर्थमेव तत्र प्रधानहोमानुष्ठानादिकम् इत्यादिकमपि सर्वं क्रियते। तत्र आक्षेपाः बहवः अधुनातने काले अधुना उद्घाट्यन्ते बहुभिः अल्पज्ञैः, असूयया वा स्वेच्छया वा किमपि कारणान्तरम् अहं न वक्तुं प्रभवामि।
परन्तु भवन्तोऽपि जानन्ति अहमपि जानामि, परन्तु वचनकाले अस्माभिः वक्तुं नैव शक्यते इति बुद्ध्या तूष्णीं वदामि तावदेव। परन्तु सोमः प्रथमो विविधे गन्धर्वो विविध उत्तरः, तृतीयो अग्निष्टेपतिस्तुरीयस्ते मनुष्यजाः, सोमो ददद्गन्धर्वाय गन्धर्वो ददग्नये रयिञ्च पुत्राकुश्चादादग्निर्मह्यमथो इमाम् इति वर्तते। कन्यामुद्दिश्य कन्याविषये वरः एवं वदति, सोमः प्रथमो विविधे गन्धर्वो विविध उत्तरः। विविधे तत्र लब्धवान् इति विवरणम्। अनन्तरं गन्धर्वो विविध उत्तरः। सोमः प्रथमो विविधे कस्मिन् वयसि। अनन्तरं तृतीयो अग्निष्टेपतिस्तुरीयस्ते मनुष्यजाः इति। मनुष्यजः यः अधुनातने काले विवाहं कन्यां वूढुं स्वीकर्तुं वरः समागतः स एव अत्र मनुष्यशब्देन उच्यते। स तु पुरुषसङ्ख्या परिगणनायां चतुर्थत्वेन परिगणितो वर्तते अस्मिन् मन्त्रे। एवं खलु? अस्तु, एवं स्थिते प्रथमतः तर्हि अधुना कन्यायाः विवाहकालः कः इति प्रथमतः निर्णयः कर्तव्यः। परं प्राचीनकालानुसारेण अष्टवत्सा भवेत् कन्या इत्येवं रूपेण स्मृतिवाक्यानुसारेण 10 वर्षपर्यन्तं तन्मध्ये एव विवाहः चलति इति अङ्गीकर्तुं शक्यते। तदनुसारेण बाल्ये वयसि अत्र वयः विभक्तं कर्तव्यं भवति। बाल्यं तदनन्तरकालः तदनन्तरकालः इत्येवं चतुर्धा विभक्तं भवतु। एवं विभक्तं चेत् बाल्ये अत्यन्तं वयसि सोमः तस्मिन् शरीरे अधिष्ठानदेवतात्वेन स्थित्वा तां पोषयति इत्येवं रूपेण अर्थो वक्तव्यः। लब्धवान् इत्युक्ते पोषणार्थं लब्धवान् इत्येव अर्थो वक्तव्यः। एते अधुनातने काले पतिशब्दप्रयोगबलात् सोमः भर्ता, अनन्तरं गन्धर्वो भर्ता इत्येवं रूपेण खलु विपरीततया वदन्ति। भर्ता इत्युक्ते भार्या भर्ता, एवं खलु? भार्याभर्तृसम्बन्धः। कदा भार्याभर्तृसम्बन्धादिकम् उत्पाद्योत्पादकत्वसम्बन्धः? यस्मिन् काले स्त्रियः सन्तानोत्पत्तिर्भविष्यति तदानीं तु भर्तृः वयः कीदृशं भविष्यति इत्युक्ते तदनुसारेण तादृशं वयः अधुना बाल्ये वर्षत्रय मध्ये सोमस्य अधिकारः इति ज्ञायते। तन्मध्ये सोमः इमां भार्यात्वेन स्वीकृत्य सन्तानम् उत्पादयति वा? ते वदन्तु काम। वाग् आगच्छति वा? उक्तं प्रभवन्ति वा? उक्तं चेदपि सर्वे अङ्गीकुर्युर्वा? किमर्थं भर्ता भर्ता इत्येतावन्मात्रेण कथनमात्रेण को लाभः तेषाम्? अतः सोमः प्रथमो विविधे तत्र तत्त्वं किमपि ज्ञातव्यं भवति। अनन्तरं एतावत्पर्यन्तम् इदं पश्यन्तु, सोमः देवतात्मा, गन्धर्वः गन्धर्वविशेषः, सोऽपि देवताविशेषः, तृतीयो अग्निः देवताविशेषः, अनन्तरं सोमः प्रथमो विविधे गन्धर्वो विविध उत्तरः, तृतीयो अग्निष्टेपतिः अग्निः देवताविशेषः, तुरीयस्य मनुष्यजाः इति तुरीयः मनुष्यः, तस्मात् प्राचीनाः सर्वेपि देवताविशेषाः। किं मानवस्त्रियः देवताः भर्तारः इति वक्तुं शक्यते वा? रामायणे जानकीं प्रति दर्शनादिकं राक्षसस्त्रियः यदा स्वाधीनीकर्तुं कुर्वन्ति तत्काले जानक्या इदमुक्तम्, इहे राक्षस्यः, अहं तु मनुष्यस्त्री, राक्षसानां भार्यात्वेन अहम् उपयोक्तुं शक्या, अयोग्या च। मनुष्यस्त्रियः मनुष्य एव भर्ता भवितुमर्हति। राक्षसानां राक्षसस्त्रिय एव भार्यात्वेन भवितुमर्हन्ति।
नाहम् अहं तु मनुष्य स्त्री इत्येवं रूपेण स्पष्टतया तया उक्तमिति रामायणे स्पष्टतया वर्तते। अतः तुरीयस्ते मनुष्यजाः इति अन्ते मनुष्यजत्वेन मनुष्य संकीर्तनं भवति इति कृत्वा मनुष्य एव भर्ता भवितुमर्हति अस्याः मनुष्यस्त्रियः। तस्मात् प्राचीनः यः सोमो वा गन्धर्वो वा अग्निर्वा देवताविशेषाः ते कथं वा भर्तारः भवितुमर्हन्ति। अपि च तत्काले भार्याभर्तृसम्बन्धः कथं वा कल्प्यते। कल्पनाविषये कल्पनया को लाभः, किं लब्धं भविष्यति। तदनन्तरं रक्षणार्थम् अस्माकमपि शरीरे तत्तद् इन्द्रिय अधिष्ठातृ देवताः सन्ति इति अध्यात्मविद्यानुसारेण अस्माभिरुच्यते। सूर्यस्य अधिष्ठातृ देवता विशेषः अक्ष्णोः सूर्यानुग्रहेण अक्ष्णां शक्तिः दर्शनशक्तिर्भविष्यति। एवं रूपेण तत्तद् इन्द्रियाणां तत्तद् अधिष्ठातृ देवताः शरीरे स्थित्वा इन्द्रियाणि संरक्षन्ति, तादृश सामर्थ्यं सम्पादयन्ति। तदनुसारेणैव इन्द्रियाणां पाठम् अस्माकं लभ्यते इति अध्यात्मविद्या प्रवादः। देवतासम्बन्धं विना किमपि न चलति कुत्रापि इति कृत्वा अस्याः विषयेपि देवतानुग्रहः प्रथमतः दैवानुग्रहः सोमानुग्रहः भविष्यति। तदनन्तरं गन्धर्वानुग्रहः, तदनन्तरं लावण्यं सम्पादकः गन्धर्वः। तदनन्तरकाले शरीरे लावण्यं दृश्यते स्त्रिया शरीरे, बालिकायाः शरीरे, न तु स्त्रिय इति सामान्येन नोच्यते मया। बालिकायाः शरीरे लावण्यसम्पादकः गन्धर्वः। अनन्तरकाले तृतीयो अग्निः, कामाग्निसम्पादकः अनन्तरकाले अग्निः। तदनन्तरं मनुष्यस्य अधिकारः, अयमेव पतिः। पतिर्नाम रक्षकः इत्यर्थः। ते तु पूर्वं तां रक्षित्वा तत्तदवस्थासु तदीय लावण्य मार्दव कामाग्नि इत्येवं रूपेण सर्वमपि सम्पाद्य यथा इयं वराय योग्या दातुं भार्यात्वेन स्वीकर्तुं वराय योग्या भविष्यति, तदनुसारेण एते देवाः तां तादृशीम् अकुर्वन्नित्यर्थः। यथा पिता अन्नदानादिना वस्त्रसम्पादनेन वा वस्त्रधारणादिना वा विद्याबोधनेन वा इतोपि सत्प्रवर्तनादि उपदेशेन वा यथा पिता तां वर्धयित्वा स्वगृहे तावत् पर्यन्तं यदा वराय ददाति तावत् पर्यन्तम् एवं सर्वमपि परिकल्प्य सम्पाद्य तादृशीं योग्यां कृत्वा ददाति। तद्वदेव तदीय विधानस्य देवानामपि आनुकूल्यम् अनुग्रहश्च तदनन्तरं सहकारिकारणत्वेन भवति इति अस्माभिः अङ्गीकर्तव्यं भवति। एवं रूपेण मन्त्रार्थविज्ञानम् अस्माभिः सम्पादनीयं भवति। स्वेच्छानुसारेण अस्माभिः न वक्तव्यम्। एवं सोमः प्रथमो विविधे गन्धर्वो विविध उत्तरः तृतीयो अग्निष्टे पतिस्तुरीयस्ते मनुष्यजाः। मनुष्यज विशेषणं सोमो ददद्गन्धर्वाय गन्धर्वो दददग्नये रयिञ्च पुत्रागुश्चादादग्निर्मह्यमथो इमाम्। प्रथमतः एवं तेन सम्पादनीयं सर्वमपि सम्पाद्य तदनन्तरं लावण्यादिकं त्वम् इतः परं सम्पादय इत्येवं रूपेण गन्धर्वं प्रति सोमः इमां समर्प्य तदीय लावण्यादि सम्पादने प्रेरयति इत्यर्थः। अनन्तरम् अग्नये स तु ददाति तस्यां कामाग्नि उत्पादनादि सम्पादनार्थम् इत्येवं रूपेण। अनन्तरं रयिञ्च पुत्रागुष्ट, तदनन्तरं वरुः वदति सोमो ददद्गन्धर्वाय गन्धर्वो दददग्नये रयिञ्च पुत्रागुश्चादादग्निर्मह्यमथो इमाम्। तदनन्तरम् अग्निः मां मह्यं त्वाम् अदुः अदात् इति वर्तते। अत्र अददतु इति अदात् इत्यर्थे लुङ् प्रयोगः। भूतसामान्ये अयं लुङ् प्रयोगः भूतसामान्ये वर्तते।
अदातु इति वर्तते। अदात् इत्युक्ते नो चेत् लङ्प्रयोग भूतविशेषार्थे अनद्यतनभूतार्थे भूतकालिकप्रयोगः कश्चन वर्तते, भूतसामान्ये प्रयोगः कश्चन वर्तते। अयञ्च भूतसामान्यवाचकः प्रयोगः इत्युक्ते बहुकालात् पूर्वमपि इत्यर्थो वक्तुं शक्यते। तत्र व्याकरणे आशंसायां भूतबच्चा इति एकं सूत्रमस्ति। अयञ्च प्रयोगः कथं वा सङ्गच्छते? इतः पूर्वमेव रयिञ्च पुत्रांश्च मह्यम् अग्निः अदात् इति त्वया साकं मह्यम् अदात् अग्निः इति वरः तां प्रति वदति। अर्थः कः? कथं वा अर्थवर्णनं कर्तव्यं, मन्त्रार्थो वक्तव्यः इति चेत् अधुनातने काले पुत्रोत्पत्तिः भविष्यति वा? पूर्वमेव अस्याः पुत्राः सन्ति वा? इयं च पुत्रवती वा? पुत्रवतीम् इयं विवाहं गृह्णाति वा अयं? तादृशस्थितिरेव तस्याः नास्ति। रयिञ्च पुत्रागुश्चात् धनसम्पादनम् अस्तु, कदाचित् पित्रा अधिकं धनं दत्तं चेत् पुत्र धनसम्पत्तिः लब्धा इति वक्तुं शक्येत। तथापि पितुः सर्वस्यापि धनदाने सामर्थ्यं सर्वेषामपि अस्ति इति न वक्तुं शक्यं खलु। यः कश्चन दाता, यः कश्चन अधिकधनिकः स्यान्नाम स तु दातुं प्रभवति वा न वा इति शून्यो विषयः, आस्तां स च विषयः। परन्तु यः कश्चन ददाति अस्तु, तदानीं तु धनं लभ्येत, प्राप्तुं शक्येत, वरः स्वीकर्तुं प्रभवति वा इति वक्तुं शक्यम्। अस्तु, परं पुत्रसम्पत्तिः कथं वा भविष्यति? अल्पे वयसि पुत्रार्थमेव धर्म प्रजा सम्पत्त्यर्थं स्त्रियमुद्वहे इति सङ्कल्पे पुत्रार्थं सत्सन्तान सौभाग्यं गृह्णामि ते सुप्रजास्त्वा इति मन्त्रार्थविचारे सुप्रजास्त्वाय सत्सन्तान सौभाग्य सिद्ध्यर्थमेव अहं त्वदीयं हस्तं गृह्णामि इति वदति। पूर्वमेव सन्ततिरस्ति चेत् इतः परं किमर्थं एतादृश विवरणं? पुत्रवतीं कन्याम् अधुनातने काले अहं तु पुत्रवती, मम विवाहार्थं त्वम् अङ्गीकरोषि वा इति या काचन वरं पृच्छति चेत् स तु अङ्गीकरोति वा? प्रायशः न अङ्गीकरोति। आचार्यः, एतां धारां निरोधाय गन्तुं न शक्नोमि, परन्तु अद्य तु कार्यक्रमः अपि तु अस्ति। धन्यवादाः। एवं रूपेण मन्त्रार्थविचारादिकं सर्वमपि कर्तव्यं भवति इत्येवं एतावदुक्त्वा समयातीतो भवति इति भिया विरम्यते। क्षम्यतां, कार्यक्रमः अपि तु अस्ति। एतावदेव। नमस्काराः। You have all seen how actually the juggernaut, it was a juggernaut. It was just flowing like a Ganga Pravaha. He was not able to stop himself, and I was not able to stop him. Just taking that one single part of one single criticism of people claiming that there is a marriage to the other 4 people before the bridegroom marries. How much of Shastra is there? How much of nuanced explanation is required for this? I cannot thank you enough, Acharya. Actually, we are all completely indebted to you. This recording will be uploaded. The entire world will be benefited.
by uploading. Now we will move on to uh, uh, the next speaker, Pranav Kumar Vasishta. He's going to talk about the topic. 1 minute. मम अन्यत्र गन्तुम् अवकाशः दीयते वा खलु? अस्तु अस्तु आचार्यः, अस्तु आचार्यः, धन्यवादाः, साष्टाङ्गप्रणामाः, धन्यवादाः आचार्य. His topic is creating space for Tatvika Swatantra, outlining response to Vidura Vyavahara. This is not, yeah, I should, no. Okay, creating space for Tatvika Swatantrata, outlining responses to Shastra Viruddha Vyavahara. Shastra Viruddha Vyavahara. Okay. Over to you, Pranav Kumarji. Pranav Kumar is, as I already mentioned in the morning, is a very unique person with extreme technology background from Triple IT Hyderabad. He is deeply entrenched into Shastric learning also, particularly in the area of constitutional wisdom, Dharma Shastra, law, political science, political thought, all these areas. And he is an expert on modern Indian history of Indian thought also, Shastric Indian thought also. He has got enormous data and based on research about the contemporary modern period, colonial period responses from the Shastric side. Over to you, Pranav Kumarji. Thank you, Nagaraj. नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजाय नमोस्तु रुद्रेन्द्र यमानिलेभ्यो नमोस्तु चन्द्रार्कमरुत्कणेभ्यः वादतोषितविश्वेशं धर्ममार्गप्रवर्तकं वन्दे हरिहरानन्दं करपात्रं जगद्गुरुम्